गङ्गातरङ्गरमणीयजटा गौरीनिरन्तरविभूषितवामभागम् नारायणप्रियमनङ्गमदापहारम् वामभागं नारायणप्रियमनङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं वाचा अनेकगुणस्वरूपम् वागीशविष्णुसुरसेवितपादपीठं वामेन विग्रहवरेण कलत्रवन्तं वारणसीपुरपतिं भज विश्वनाथं भूताधिपं बु भुजगभूषणभूषिताङ्गम् व्याघ्राजिनां भरधरं जटिलं त्रिनेत्रं पाशाङ्कुशभयवरप्रदशूलपाणिं वारा वाराणसीपुरपतिं भज विश्वनाथं सीतां सुशोभितकिरीटविराजमानं फालेक्षणानलविभुशोहितपञ्चबाणम्

णसी पुरपथिं भज विश्वनाथं तेजोमयं सगुणनिर्गुणम् अद्वितीयम् आनन्दकन्द अपराजितम् अप्रमेयं नागात्मकं सकलनिष्कलमात्मरूपं वाराणसी पुरपथिं भज विश्वनाथम् आशां विहाय परिहृत्य परस्य निन्दा पापेततिं च सुनिवर्यमनः आधाय हृत्कमलमद्यगतं परेश वाराणसी पुरपतिं भज विश्वनाथम् रागादिदोषरहितं स्वजनं तरागं वैराग्यशान्तिनिलयं गिरिजसहायम् माधुर्यधैर्यसुभगं गरालभिरामं वाराणसी पुरपथं भज विश्वनाथं वाराणसी पुतेस्तवरं शिवस्य व्याक्ताततं नष्टकमिदं पतये मनुष्य विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं वाराणसीपुरपतिं भज विश्वनाथं विश्वनादाष्टकमिदं पुण्यं यः पटे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह